शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। नमः शिवाय सर्वाय देवदेवाय वै नमः। रुद्राय भुवनेशाय शिवरूपाय वै नमः। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। त्वं शिवस्त्वं महादेव ईश्वरः परमेश्वरः ब्रह्म विष्णुश्च रुद्रश्च पुरुषः प्रकृतिस्तथा। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। त्वं कालस्त्वं यमो मृत्युर्वरुणस्त्वं कुबेरकः इन्द्रसूर्यः शशाङ्कश्च ग्रहनक्षत्रकारकः। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। पृथिवी सलिलं त्वं हि त्वम् अग्निर्वायुर्येव च आकाशं त्वं परं शून्यं सकलं निष्कलं तथा। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। अशुचिर्वा शुचिर्वापि सर्वकामगतोऽपि वा चिन्तयेद्देवमीशानं स बाह्याभ्यन्तरः शुचिः। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। नमस्ते देवदेवेश त्वत्प्रसादात् वदाम्यहम् वाक्ये हीनेऽतिरिक्ते वा मां क्षमस्व सुरोत्तमा। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। नमस्ते देवदेवेश ईशान वरदाच्युत मम सिद्धिं भूयाश्च सर्वकार्येषु शङ्कर। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। ब्रह्मा विष्णु ईश्वरश्च महादेव नमोऽस्तु ते। सर्वकार्यं प्रसिद्ध्यतां क्षमानुग्रह कारणा। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। शिवकवचम्। अस्य श्रीशिवकवचस्तोत्रमहामन्त्रस्य ऋषभयोगीश्वर ऋषिः, अनुष्टुप् छन्दः, श्रीसाम्ब सदाशिवो देवता। ॐ बीजम्, नमः शक्तिः, शिवायेति कीलकम्। मम साम्ब सदाशिव प्रीत्यर्थे जपे विनियोगः। ॐ सदाशिवाय अङ्गुष्ठाभ्यां नमः। नं गङ्गाधराय तर्जनीभ्यां नमः। मं मृत्युञ्जयाय मध्यमाभ्यां नमः। शिं शूलपाणये अनामिकाभ्यां नमः। वां पिनाकपाणये कनिष्ठिकाभ्यां नमः। यं उमापतये करतलकरपृष्ठाभ्यां नमः। ॐ सदाशिवाय हृदयाय नमः। नं गङ्गाधराय शिरसे स्वाहा। मं मृत्युञ्जयाय शिखायै वषट्। शिं शूलपाणये कवचाय हुम्। वां पिनाकपाणये नेत्रत्रयाय वौषट्। यं उमापतये अस्त्राय भट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। वज्रदंष्ट्रं त्रिनयनं कालकण्ठमरिन्दमम् सहस्रकरमत्युग्रं वन्दे शम्भुम् उमापतिम्। रुद्राक्षकङ्कणलसत्करदण्डयुग्मः पालान्तरालसितभस्मधृतत्रिपुण्ड्रः पञ्चाक्षरं परिपठन् वरमन्त्रराजम् ध्यायन् सदा पशुपतिं शरणं व्रजेथाः। अतः परं सर्वपुराणगुह्यम् निःशेषपापौघहरं पवित्रम् जयप्रदं सर्वविपत्प्रमोचनम् वक्ष्यामि शैवं कवचं हितायते। लं पृथिव्यात्मने गन्धं समर्पयामि। हं आकाशात्मने पुष्पैः पूजयामि। यं वायुआत्मने धूपम् आघ्रापयामि। रं अग्न्यात्मने दीपं दर्शयामि। वं अमृतात्मने अमृतं महानैवेद्यं निवेदयामि। सं सर्वात्मने सर्वोपचारपूजां समर्पयामि। ऋषभ उवाच। नमस्कृत्य महादेवं विश्वव्यापिनमीश्वरम् वक्ष्ये शिवमयं वर्म सर्वरक्षाकरं नृणाम्। शुचौ देशे समासीनो यथावत्कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययम्। हृत्पुण्डरीकान्तरसन्निविष्टम् स्वतेजसा व्याप्तनभोऽवकाशम् अतीन्द्रियं सूक्ष्ममनन्तमाद्यम् ध्यायेत्परानन्दमयं महेशम्। ध्यानावधूता अखिलकर्मबन्धः चिरं चिदानन्दनिमग्नचेताः। षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षाम्। मां पातु देवो अखिलदेवतात्मा संसारकूपे पतितं गभीरे। तन्नाम दिव्यं परमन्त्रमूलम् धुनोतु मे सर्वमघं हृदिस्थम्। सर्वत्र मां रक्षतु विश्वमूर्तिर्ज्योतिर्मयानन्दघनश्चिदात्मा। अणोरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात्। यो भूस्वरूपेण बिभर्ति विश्वं पायात् स भूमेर्गिरिशो अष्टमूर्तिः। योपां स्वरूपेण नृणां करोति सञ्जीवनं सोऽवतु मां जलेभ्यः। कल्पावसाने भुवनानि दग्ध्वा सर्वाणि यो नृत्यति भूरिलीलः। सकालरुद्रो अवतु मां दवाग्नेः वात्यादिभीतरे अखिलाच्च तापात्। प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः। चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितो रक्षतु मामजस्रम्। कुठारखेटाङ्कुशशूलढक्का कपालपाशाक्षगुणान् दधानः। चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायादघोरो दिशि दक्षिणस्याम्। कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः। त्र्यक्षश्चतुर्वक्त्र उरुप्रभावः सद्योऽधिजातो अवतु मां प्रतीच्याम्। वराक्षमालाभयटङ्कहस्तः सरोजकिञ्जल्कसमानवर्णः। त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः। वेदाभयेष्टाङ्कुशटङ्कपाश कपालढक्काक्षरशूलपाणिः। सितद्युतिः पञ्चमुखोऽवतान्मां ईशान ऊर्ध्वं परमप्रकाशः। मूर्धानमव्यान्मम चन्द्रमौलिः भालं ममाव्यादथ भालनेत्रः। नेत्रे ममाव्याद्भगनेत्रहारी नासां सदा रक्षतु विश्वनाथः। पायाच्छ्रुति मे श्रुतिगीतकीर्तिः कपोलमव्यात् सततं कपाली। वक्त्रं सदा रक्षतु पञ्चवक्त्रो जिह्वां सदा रक्षतु वेदजिह्वः। कण्ठं गिरीशो अवतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः। दोर्मूलमव्यान्मम धर्मबाहुः वक्षस्थलं दक्षमखान्तको व्यात्। ममोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान्मदनान्तकारी। हेरम्बतातो मम पातु नाभिं पायात्कटिं धूर्जटिरीश्वरो मे। ऊरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरो व्यात्। जङ्घायुगं पुङ्गवकेतुरव्यात् पादौ ममाव्यात् सुरवन्द्यपादः। महेश्वरः पातु दिनानि यामे मां मध्ययामे अवतु वामदेवः। त्रिलोचनः पातु तृतीययामे वृषध्वजः पातु दिनान्त्ययामे। पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे। गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम्। अन्तःस्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिस्थिरं माम्। तदन्तरे पातु पतिः पशूनाम्। सदाशिवो रक्षतु मां समन्तात्। तिष्ठन्तमव्याद्भुवनैकनाथः पायाद्वजन्तं प्रमथाधिनाथः। वेदान्तवेद्यो अवतु मां निषण्णम्। मामव्ययः पातु शिवः शयानम्। मार्गेषु मां रक्षतु नीलकण्ठः। शैलादिदुर्गेषु पुरत्रयारिः। अरण्यवासादिमहाप्रवासे पायान्मृगव्याध उदारशक्तिः। कल्पान्तकालोग्रपटुप्रकोप स्फुटाट्टहासोच्चलिताण्डकोशः। घोरारिसेनार्णवदुर्निवार महाभयाद्रक्षतु वीरभद्रः। पत्यश्वमातङ्गरथावरूथिनी सहस्रलक्ष्यायुतकोटिभीषणम्। अक्षौहिणीनां शतमाततायिनां छिन्द्यान्मृडो घोरकुठारधारया। निहन्तु दस्यून् प्रलयानलार्चिरः ज्वलत्त्रिशूलं त्रिपुरान्तकस्य। शार्दूलसिंहर्क्षवृकादिहिंस्रान् सन्त्रासयत्वीशधनुः पिनाकः। दुःस्वप्न दुःशकुन दुर्गति दौर्मनस्य दुर्भिक्ष दुर्व्यसन दुस्सह दुर्यशांसि। उत्पात ताप विषभीति समद्ग्रहार्तिम् व्याधिंश्च नाशयतु मे जगतामधीशः। ॐ नमो भगवते सदाशिवाय सकलतत्त्वात्मकाय सकलमन्त्रस्वरूपाय सर्वयन्त्राधिष्ठिताय सर्वतन्त्रस्वरूपाय सर्वतत्त्वविदूराय ब्रह्मरुद्रावतारिणे नीलकण्ठाय पार्वती मनोहरप्रियाय सोमसूर्याग्निलोचनाय भस्मोद्धूलितविग्रहाय महामणिमकुटधारणाय माणिक्यभूषणाय सृष्टिस्थितिप्रलयकालरौद्रावताराय दक्षाध्वरध्वंसकाय महाकालभेदनाय मूलाधारैकनिलयाय तत्त्वातीताय गङ्गाधराय सर्वदेवादिदेवाय षडाश्रयाय वेदान्तसाराय त्रिवर्गसाधनाय अनन्तकोटिब्रह्माण्डनायकाय अनन्त वासुकी तक्षक कार्कोटक शङ्ख कुलिक पद्म महापद्मेति अष्टमहानागकुलभूषणाय प्रणवस्वरूपाय चिदाकाशाय आकाशदिक्स्वरूपाय ग्रहनक्षत्रमालिने सकलाय कळङ्करहिताय सकललोकैककर्त्रे सकललोकैकभर्त्रे सकललोकैकसंहर्त्रे सकललोकैकगुरवे सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकलवेदान्तपारगाय सकललोकैकवरप्रदाय सकललोकैकशङ्कराय सकलदुरितार्तिभञ्जनाय सकलजगद्भयङ्कराय शशाङ्कशेखराय शाश्वतनिजावासाय निराकाराय निराभासाय। निरामयाय निर्मलाय निर्मदाय निश्चिन्ताय निरहङ्काराय निरङ्कुशाय निष्कळङ्काय निर्गुणाय निष्कामाय निरूपप्लवाय निरुपद्रवाय निरवद्याय निरन्तराय निष्कारणाय निरान्तकाय निष्प्रपञ्चाय निस्सङ्गाय निर्द्वन्द्वाय निराधाराय नीरागाय निष्क्रोधाय निर्लोपाय निष्पापाय निर्भार्याय निर्विकल्पाय निर्भेदाय निष्क्रियाय निस्तुलाय निस्संशयाय निरञ्जनाय निरुपमविभवाय नित्यशुद्धबुद्धमुक्तपरिपूर्णसच्चिदानन्दाद्वयाय परमशान्तस्वरूपाय परमशान्तप्रकाशाय तेजोरूपाय तेजोमयाय तेजोऽधिपतये जय जय रुद्र महारुद्र महारौद्र भद्रावतार महाभैरव कालभैरव कल्पान्तभैरव कपालमालाधर खट्वाङ्गचर्म खड्गधर पाशाङ्कुश डमरु शूल चाप बाण गदा शक्ति भिन्दी पाल तोमर मुसल मुद्गर पाश परिघ भुशुण्डी शतघ्नी चक्राद्यायुध भीषणाकार सहस्रमुखदंष्ट्रकराळवदन विकटाट्टहास विस्फारिति ब्रह्माण्डमण्डल नागेन्द्रकुण्डल नागेन्द्रहार नागेन्द्रवलय नागेन्द्रचर्मधर नागेन्द्रनिकेतन मृत्युञ्जय त्रयम्बक त्रिपुरान्तक विश्वरूप विरूपाक्ष विश्वेश्वर वृषभवाहन विषविभूषण विश्वतोमुख सर्वतोमुख मां रक्ष रक्ष ज्वल ज्वल प्रज्वल प्रज्वल महामृत्युभयं शमय शमय अपमृत्युभयं नाशय नाशय रोगभयम् उत्सादयोत्सादय विषसर्पभयं शमय शमय चोरान् मारय मारय मम शत्रून् उच्चाटयोच्चाटय त्रिशूलेन विदारय विदारय कुठारेण भिन्धि भिन्धि खड्गेन छिन्दि छिन्दि खट्वाङ्गेन विपोधय विपोधय मुसलेन निष्पेषय निष्पेषय बाणैः सन्ताडय सन्ताडय यक्षरक्षांसि भीषय भीषय अशेषभूतान् विद्रावय विद्रावय कूष्माण्डभूतवेताळमारीगण ब्रह्मराक्षसगणान् सन्त्रासय सन्त्रासय मम अभयं कुरु कुरु मम पापं शोधय शोधय वित्रस्तं माम् आश्वासय आश्वासय नरकमहाभयान् माम् उद्धर उद्धर अमृतकटाक्षवीक्षणेन माम् आलोकय आलोकय सञ्जीवय सञ्जीवय क्षुत्तृष्णार्तं माम् आप्यायय आप्यायय दुःखातुरं माम् आनन्दय आनन्दय शिवकवचेन माम् आच्छादय आच्छादय हर हर मृत्युञ्जय त्रयम्बक। सदाशिव परमशिव नमस्ते नमस्ते नमः। ॐ सदाशिवाय अङ्गुष्ठाभ्यां नमः। नं गङ्गाधराय तर्जनीभ्यां नमः। मं मृत्युञ्जयाय मध्यमाभ्यां नमः। शिं शूलपाणये अनामिकाभ्यां नमः। वां पिनाकपाणये कनिष्ठिकाभ्यां नमः। यं उमापतये करतलकरपृष्ठाभ्यां नमः। ॐ सदाशिवाय हृदयाय नमः। नं गङ्गाधराय शिरसे स्वाहा। मं मृत्युञ्जयाय शिखायै वषट्। शिं शूलपाणये कवचाय हुं। वां पिनाकपाणये नेत्रत्रयाय वौषट्। यं उमापतये अस्त्राय भट्। भूर्भुवः सुवरोमिति दिग्विमोकः। ऋषभ उवाच इत्येतत्परमं शैवं कवचं व्याहृतं मया। सर्वबाधाप्रशमनं रहस्यं सर्वदेहिनां। यः सदा धारयेन्मर्त्यः शैवं कवचमुत्तमम्। न तस्य जायते कापि भयं शम्भोरनुग्रहात्। क्षीणायुः प्राप्तमृत्युर्वा महारोगहतोऽपि वा। सद्यः सुखमवाप्नोति दीर्घमायुश्च विन्दति। सर्वदारिद्र्यशमनं सौमाङ्गल्यविवर्धनम्। यो धत्ते कवचं शैवं सदेवैरपि पूज्यते। महापातकसङ्घातैर्मुच्यते चोपपातकैः। देहान्ते मुक्तिमाप्नोति शिववर्मानुभावतः। त्वमपि श्रद्धया वत्स शैवं कवचमुत्तमम्। धारयस्व मया दत्तं सद्यः श्रेयो ह्यवाप्स्यसि। श्रीसूत उवाच इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसूनवे। ददौ शङ्खं महारावं खड्गं च अरिनिषूदनम्। पुनश्च भस्म सम्मन्त्र्य तदङ्गपरितोऽस्पृशत्। गजानां षट्सहस्रस्य त्रिगुणस्य बलं ददौ। भस्म प्रभावात् सम्प्राप्त बलैश्वर्यधृतिस्मृतिः। स राजपुत्रः शुशुभे शारदर्क इव श्रिया। तमाह प्राञ्जलिं भूयः स योगि नृपनन्दनम्। एष खड्गो मया दत्तस्तपो मन्त्रानुभावतः। शितधारमिमं खड्गं यस्मै दर्शयसे स्फुटम्। स सद्यो म्रियते शत्रुः साक्षान्मृत्युरपि स्वयम्। अस्य शङ्खस्य निर्हादं ये शृण्वन्ति तवाहिताः। ते मूर्च्छिताः परिष्यन्ति न्यस्तशस्त्राविचेतनाः। खड्गशङ्खाविमौ दिव्यौ परसैन्यविनाशकौ। आत्मसैन्यस्वपक्षाणां शौर्यतेजो विवर्धनौ। एतयोश्च प्रभावेन शैवेन कवचेन च द्विषट्सहस्रनागानां बलेन महतापि च। भस्मधारणसामर्थ्याच्छत्रुसैन्यं विजेष्यसे। प्राप्य सिंहासनं पित्र्यं गोप्तासि पृथिवीमिमान्। इति भद्रायुषं सम्यगनुशास्य समातृकम्। ताभ्यां सम्पूजितः सोऽथ योगी स्वैरगतिर्ययौ। ॐ नमः शिवाय।